वेदाधरा पुष्टि गौरी तुष्टि प्रभाधृति एता विपाहितनुभिः अष्टाभिर्मां सरस्वती सरस्वत्यै नमो नित्यं भद्रकाल्यै नमो नमः वेद वेदान्त वेदांग विद्यास्थानेभ्य एव च माता स्मदीय पदपङ्कजभक्तियुक्तां ये त्वां भजन्ति निखिलानपरान् विहाय तेने जरत्वमिहयान्ति कलेवरेण भुवद्भिवायुगगनाम्बुलिम्बेन व्यासवन्दनम् ॐ व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः नमोऽस्तु ते व्यासविशालबुद्धे पुल्लारविन्दाय पात्रनेत्र येन त्वया भारततैलपूर्ण प्रज्वालितो ज्ञानमया प्रदीप प्रज्वालितो ज्ञानमया प्रदीप साधनादिपवित्रीकरणम् ॐ पुनादिते पवित्रत्वं सोमस्वं सूर्यस्य दुहिता वायेन शाश्वतः ॐ पुनन्तु मा देवजनाः पुनन्तु मनसाय पुनन्तु विश्वाभूतानि जातवेदः पुनीहिमा ॐ यत्ते पवित्रमर्चसि अग्ने विततमन्तर ब्रह्म तेन पुनातु मा ॐ पवमानस्योऽद्यः पवित्रेण चक्षुषि यः पोता स पुनातु मा ॐ उमाभ्यां देवसविता पवित्रेण सरेण च मां पुनीः विश्वतः मङ्गलाचरणम् ॐ भद्रं कर्णेभिः शृणुयामदेव भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरष्टैस्तुष्ट्वागुंसस्तनोभिः यशेमहि देवहितं यदायुः पवित्रीकरणम् లేవా అంటే ఉన్నాయి కానీ పెట్టే వివరాలు పెట్టాలి కదా సరిపోతే ఉన్నాయి పెడితే సార్ పోయింది తీయడానికి నేను పెట్టలేదు మత్తుగానే సార్ తప్పు पवित्रो सर्वावस्थांगतो विवाह यस्मरे पुंडरीकाक्षं सभायामनकैशुचिः ॐ पुनातु पुंडरीकाक्षा पुनातु पुंडरीकाक्षा पुनातु आचमनम् ॐ अमृतोपस्यामसि स्वाहा अमृतोऽभिधानमसि स्वाहा ॐ सत्यं यशस्वी मैत्रीशयदां स्वाहा शिखावन्दनम् ॐ चिद्रूपिणि महामाये दिव्यतेजसमन्विते कृष्णदेवि शिखामध्ये तेजोवृद्धिं कुरुष्य मे तेजोवृद्धिं कुरुष्य मे प्राणायामः ॐ ॐ तत्सवितुर्वरेण्यं देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ आपो ज्योतिरसामृतं ब्रह्म भूर्भुवस्वरो ॐ वाङ्मयं ॐ कन्यौर्मेस्तोत्रमस्तु ॐ भागोर्मे भरमस्तु ॐ भूर्वोर्मे भोजमस्तु ॐ अनिष्टानि मेघानि तत्सर्वाणि सर्वसन्तु गृही पूजनम् ॐ पुण्यकया सुखलोका देवी तमिष्मनाथुम पञ्चलाय मां देवी पवित्रं कुरुशासनम् पवित्रं कुरुशासनम् संकल्पः ॐ विष्णु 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 श्रीमन्भगवतो महापुरुषस्य विष्णुराज्ञाय वर्तमानस्य श्री ब्रह्मो
आश्विजमासे शुक्लपक्षे पंचम्यादितौ अनुराधा ज्येष्ठा नक्षत्रे मंगलवासरे नववासरे नक्षत्रे नाहं सत्सर्वोपि सर्वमङ्गलाय विष्णुरूपे मूलाय भगवत्याय आत्मज्ञानाय वातावरणपरिष्काराय भगवत्याय प्राणपुरुषार्थं करिष्ये प्रयोजनाय च प्रजाय आवाहित देवतां देवपूर्वजे नमस्कारान् सर्वं अहं करिष्ये इदा कठोर बीजन सुडु సైడ్ల మీద వేయాలి పని మంత్రం చదివినప్పుడు పెట్టుకో నువ్వు కట్టే మరి ఇట్లా ఇట్లా అయినా కట్టాలి అది ప్రాక్టీస్ ఉంటుంది అదేమో మంచిగా లేకున్నా అంటే చదువుతావా పంతులు నీకోటి ఇస్తా అయ్యో మైక్ ఇస్తా బుక్ ఇస్తా ఆయన ఏం వచ్చినాడు మామూలు డాక్టర్ పైన ఎల్ఐసిలో పనిచేస్తుందా నాకు తిన్నా సంగతి కదా అదే ఆర్టిస్టులు రిటైర్మెంట్ అయ్యాడు అందరు రిటైర్మెంట్ అయ్యారు తిరుపతి రిటైర్మెంట్ అయ్యాడు సురంజన్ రిటైర్మెంట్ అయ్యాడు తిరుపతి తిరుపతి నచ్చటి కదా గడ్డ చంద్ర తెలుసు నాకు గడ్డ చంద్ర సార్ తెలుసు నాకు తెలుసు మీరు వెంకటరాజన్ సార్ కద్ది కదా వెంకటరాజ సారు బాగా చేస్తారు బాగా చూపెట్టి మాకు అంతటి ఫోన్ చేయంగానే మీ ఇద్దరు వెళ్ళురమ్మా పేరు చెప్పండి పేరు అక్కడ పోయి పూజ చేసినప్పుడు మీరు అయిపోతే 1 by 1 అందరూ మీరు అంతా భౌతిక మొత్తం పట్టిన ఓం మాతృవత్లాలయత్రీషాద్విత్రవత్ మార్గదర్శిక నమోస్తు గణసత్తాయై శ్రద్ధాప్రజ్ఞాయుతాయ చ ఓం శ్రీ గురవే నమః ఆవాహయామి స్థాపయామి ఆసనం
आद्यं स्थापयामि ध्यायामि ॐ ध्यायातु वरदेवी ॐ श्री गायत्री नमः नमस्कारं करोमि ॐ स्तुतामया वरदा वेदमाता प्रचोदयन्तां पावमाने द्विजानान् आयुक्तानां प्रजां पशुं कीर्तिं ब्रह्मवर्चसं मह्यं दत्त्वा व्रतजं ब्रह्मलोकम् ॐ अभिष्णुदाससिद्धं पूजितो यासुरासुरैः सर्वविघ्नहरस्यै गणाधिपतये नमः ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते ॐ शुक्लाम्बरधरं विष्णुं जय सर्वविघ्नोपशान्तये सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलं तेषां विष्णोर्मङ्गलाय नमः ॐ विनायक चतुर्मुखानं ब्रह्म विष्णु महेश्वरान् सरस्वती ब्रह्माद्याओ शान्तिकार्याय सिद्धये मङ्गलमङ्गलम् ॐ मङ्गलं भगवान् विष्णु मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो मङ्गलाय तनो हरि ॐ विनायक गुरुमुखो ब्रह्म सत्यलोकपितामहः गजमण्डलेस्मिन् सर्वार्थसिद्धये ॐ शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिविद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् ॐ वन्दे देवोमापतिं वन्दे जगत्कारणं वन्दे अन्नभूषणं मृगधरं वन्दे पशूनां वन्दे सूर्यशङ्खवाहिनीनयनं वन्दे मोदभ्यं वन्दे भक्तजनस्तयत्रवरदं वन्दे शिवशङ्करम् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मृक्षीयमामृता ॐ दुर्गे स्मृता शिवीतिमशेषयन्तो स्वस्त्रै स्मृता मतिमतीव शुभान्दरासि दारिद्र्यदुःखभयहारिणिकात्वदन्य सर्वोपकारकरणाय सदा गचिता ॐ शुक्लां ब्रह्मविचारसारपरमाम् आद्यां जगद्व्यापिनी वीणा पुस्तकधारिणी अभयदा जाड्यान्धकारापहम् हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम् ॐ आधायकरणीं यश्रीं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जानवेदो मावः ॐ कालिकां तु कलातीतं कल्याणहृदयां शिवं कल्याणी नित्यं कल्याणी पूजयाम्यहम् ॐ विष्णुपादाब्जसम्भूते गङ्गे त्रिपदगामिनि धर्मद्रवेति विख्याते पापमे हरजाह्नवी ॐ पुष्करादीनि तीर्थानि गङ्गाद्याश्रयितस्थल आगच्छन्तु पवित्राणि पूजाकाले सदा नमः ॐ ब्रह्मा मुरारी त्रिपुरान्तकारी बालो शशिभूमिसुतो बुधस्य गुरोश्च शुक्रा शनिराहु केतवः सर्वे ग्रहाः शान्तिकराः भवन्तु सर्वे ग्रहाः शान्तिकराः भवन्तु ॐ गौरी पद्मा शची मेघा सावित्री विजया जया देवसेना सदा स्वाहा मातरो लोकमातरा धृतिं पुष्टिं तदा तुष्टि आत्मना कुलदेवता गणेशेनादिकार्यस्य वृद्धौ पूज्यस्य षोडश ॐ कीर्तिलक्ष्मीर्धृतिर्मेधा सिद्धिप्रज्ञा सरस्वती माङ्गल्येषु प्रपूज्यश्च सत्त्वैता दिव्यमातरा ॐ नागकृष्णसमारूढं शूलहस्तं महाबलं पातालनायकं देवं वासुदेवं नमाम्यहम् ॐ क्षेत्रपालं नमस्यामि सर्वारिष्टनिवारणान् अस्य यागस्य सिद्ध्यर्थं पूजयाराधितर्मय ॐ सर्वदेवं नमस्कारः ॐ सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः ॐ लक्ष्मीनारायणाभ्यां नमः ॐ उमामहेश्वराभ्यां नमः ॐ हिरण्यगर्भाभ्यां नमः ॐ श्रीपुरन्दराभ्यां नमः ॐ माता
समर्पयामि वस्त्रं समर्पयामि यज्ञोपवीतं समर्पयामि गन्धं विलेपयामि अक्षरान् समर्पयामि पुष्पाणि समर्पयामि धूपमाग्रापयामि दीपं दर्शयामि नैवेद्यं निवेदयामि ताम्बूलपदानि समर्पयामि दक्षिणां समर्पयामि सर्वाभागे अक्षरान् समर्पयामि ततो नमस्कारं करोमि ॐ नमो स्वनन्ताय सहस्रमूर्तये सहस्रपादाशिशिरोरुहाय सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे नमः स्वस्ति वाचनम् ॐ प्रियाणां भावयवतिजो हवामहे निधीनां निधिपतिजो हवामहे वस्वमहमजदादिकर्मदमादिकर्मदं ॐ स्वस्ति इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो हरिष्ठनेमि स्वस्ति नो बृहस्पतिर्दधातु ॐ पयप्रदिव्यां पयोषधीषु पयोदिव्यन्तरिक्षे पयोदाः पयसंसि प्रतिशस्तन्मयम् ॐ विष्णोर्नाकमसि विष्णो नक्षत्रो विष्णो शिवोऽसि विष्णो भृगोऽसि वैष्णवमसि विष्णुरेव ॐ अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता आदित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ॐ यो शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवा शान्तिः ब्रह्म शान्तिः सर्वगुण शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेवि ॐ विश्वानि देव सरितर्वितानि यद्भद्रं तन्नमास्व ॐ शान्ति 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 सर्वाणि शान्तिर्भवतु रक्षाणां पूर्वे रक्षतु वाराः आग्नेयं गरुडध्वज दक्षिणे पद्मनाभस्तु नैऋत्यां मधुसूदन पश्चिमे चैव गोविन्दो वायव्यां तु जनार्दन उत्तरे श्रीपति रक्षे ऐशान्यां हि महेश्वर ऊर्ध्वं रक्षतु दाताहो यदोऽन्तश्च रक्षतु अनुत्तमसि यस्तान् रक्षद्भिषो अपसर्पन्तु ये भूता भूमि संस्थिता ये भूता विघ्नकर्तार ते गच्छन्तु शिवाज्ञया अपक्रामन्तु भूतानि पिशाचा सर्वतो दिशं सर्वेषां विरोधेन यज्ञकर्म समारवे अग्निस्थापनम् ॐ भूर्भुवः स्वः ॐ भूर्भुवः स्वः पृथिवीवरुण तस्यास्ते पृथिवी एव यजनि ऋषेऽग्निमन्नादमन्नाध्यायादते अग्निं दूतं पुरोदये अव्यवाहमुपाब्रवे देवां आसादयादिह ॐ अग्नये नमः आवाहयामि स्थापयामि ध्यायामि गन्धाक्षरं पुष्पाणि धूपं दीपं नैवेद्यं समर्पयामि ॐ यन्माण्डलं दीप्तिकरं विशान्तं रत्नाकरं दीव्यमनादिरूपं दारिद्र्यदुःखाक्षयकारणं च पुनातुमान्तात्सनिधुर्वरीयं यन्माण्डलं देवगणैः सुपूजितं विप्रैस्तुतं मानवमूर्तिपूजितं तं देवदेवं प्रणमामि भद्रं पुनातुमान्तात्सनिधुर्वरीयम्
पुनातु मातः सवितुर्वरेण्यं यन्मानन्ति गायन्ति यक्षारसिद्धसङ्गः यन्मानं वेदविदस्मरन्ति पुनातु मातः सवितुर्वरेण्यं यन्मानवेदविदोपनीतं यज्जोगिनायोगपतानुगम्यं तत्सर्ववेदं प्रणमामि भव्यं पुनातु मातः सवितुर्वरेण्यं पुनातु मातः सवितुर्वरेण्यं पावन् बनावो देव सविता पावन् बनावो देव सविता भगवान की जय गायत्री माता की जय। ओम बुद्ध स्वामी प्रतिजामहि कनिष्ठा पूर्णेशं सुजेदानयञ्च अस्मिन् सरस्ते अद्युत्तरस्मिन् विश्वे देवाय जमानश्च श्रीगणः सविदादानम् ॐ अयं त्रयीमात्मानस्ते वेदस्य वक्तस्य चेतवनय चास्मान् प्रजया पशुभिः ब्रह्मवर्चसेन अन्नाद्वेन संवेदया स्वाहा इदमग्ने जातवेदसे इदं नमः ॐ सवितान्वितवस्य यादोर्भोजयतातिथिम् अस्मिन् हव्याजुहोतया स्वाहा इदमग्ने जातवेदसे इदं नमः ॐ सुविसिद्धाय स्वदेशे कृते नियमं तीव्रं जुहोति अग्नये जातवेदसे स्वाहा इदमग्ने जातवेदसे इदं नमः ॐ बृहज्जोचाया स्वाहा इदमग्नये अङ्गीरसे इदं नमः जलप्रशेषणम् ॐ आदित्येन मध्याय पूर्वे ॐ अमृतेन पश्चिमे ॐ सरस्वत्याय उत्तरे ॐ देवसविता प्रसवेण्यमधिपगाय देव्यो गन्धर्वैर्योग्येकः पुनातु वाचस्पतिर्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 
प्रजापतये स्वाहा इदं प्रजापतये इदं नमः ॐ इंद्राय स्वाहा इदं इंद्राय इदं नमः ॐ अग्नये स्वाहा इदं अग्नये इदं नमः ॐ सोमाय स्वाहा इदं सोमाय इदं नमः ॐ भूः स्वाहा इदं अग्नये इदं नमः ॐ भुवः स्वाहा इदं वायवे इदं नमः ॐ स्वाहा स्वाहा इदं सूर्याय इदं नमः गणपति इसको यज्ञ फोड़ इसको जितना छोड़ी श्री गणपतये वरवरदे सर्वजनम्बे वशमानाय स्वाहा इदं महागणाधिपतये इदं नमः ॐ श्री गणपतये वरवरदे सर्वजनम्बे वशमानाय स्वाहा इदं महागणाधिपतये इदं नमः ॐ श्री गणपतये वरवरदे सर्वजनम्बे वशमानाय स्वाहा गणपतये वरवरदे सर्वजनम्बे वशमानाय स्वाहा महागणाधिपतये नमः ॐ श्री गणपतये वरवरदे सर्वजनम्बे वशमानाय स्वाहा इदं महागणाधिपतये नमः ॐ गणपतये वरवरदे सर्वजनम्बे वशमानाय स्वाहा इदं महागणाधिपतये नमः ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा इदं गायत्रे इदं नमः ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्
धियो यो नः प्रचोदयात् स्वाहा इदं गायत्रे इदं नमः ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा इदं गायत्रे इदं नमः ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा इदं गायत्रे इदं नमः ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा इदं गायत्रे इदं नमः ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा इदं गायत्रे इदं नमः ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा इदं गायत्रे इदं नमः ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा इदं गायत्रे इदं नमः ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा इदं गायत्रे इदं नमः ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा इदं गायत्रे इदं नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते स्वाहा इदं गौरीदेव्यै इदं नमः ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते स्वाहा इदं गौरीदेव्यै इदं नमः ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते स्वाहा इदं गौरीदेव्यै इदं नमः ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते स्वाहा इदं गौरीदेव्यै इदं नमः ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते स्वाहा इदं गौरीदेव्यै इदं नमः ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते स्वाहा इदं गौरीदेव्यै इदं नमः नमस्ते श्रीदेशयोजिते शङ्खचक्रहस्ते महालक्ष्मी नमोऽस्तुते स्वाहा महालक्ष्मी इदं नमः नमस्ते गरुडारूढोऽसुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोऽस्तुते स्वाहा इदं महालक्ष्मी च इदं नमः सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोऽस्तुते स्वाहा इदं महालक्ष्मी च इदं नमः सिद्धिबुद्धिप्रदे देवी मुक्तिमुक्तिप्रदायिनी मंत्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तुते स्वाहा इदं महालक्ष्मी च इदं नमः आद्यन्तरहिते देवी आदिशक्ति महेश्वरी योगमेयो सम्भूते महालक्ष्मी नमोऽस्तुते स्वाहा
इदं महालक्ष्मै च इदं नमः स्थूलसूक्ष्मे महारौद्रे महाशक्ति महोदरे महापापहरे देवी महालक्ष्मी नमोस्तुते स्वाहा इदं महालक्ष्मे च इदं नमः पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेश्वरी जगन्माता महालक्ष्मी नमोस्तुते स्वाहा इदं महालक्ष्मे च इदं नमः श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्स्थिते जगन्माता महालक्ष्मी नमोस्तुते स्वाहा इदं महालक्ष्मे च इदं नमः महालक्ष्म्यष्टकं स्तोत्रं यत्पठे भक्तिमान्नरः सर्वसिद्धिमाप्नोति राज्यं प्राप्नोति सर्वदा स्वाहा इदं महालक्ष्मे च इदं नमः एककाले पठे नित्यं महापापविनाशनं विकालं यत्पठे नित्यं धनधान्यसमन्वितं विकालं यत्पठे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्ना वरदा शुभा स्वाहा इदं महालक्ष्मे च इदं नमः ओम पार्थाय प्रतिबोधितां भगवतां महावीरेण स्वयं व्यासेन गणितां पुराणमुनिनां मध्ये महाभारतम् अद्वैतामृतवर्षिणे भगवते अष्टादशाध्यायिनीम् अम्बत्वामनुसन्तदामि भगवद्गीते भवद्वेषिणे स्वाहा అమ్మకు చెమటలు వస్తాయట అంతేనా చెమటలు వస్తేనా చెమటలు వచ్చినా మీకే వస్తుందమ్మా పెట్టి ఉంది కదా మీకున్నది ఎలా ఏడో ఓం శ్రీకృష్ణ పరబ్రహ్మణే నమః శ్రీమద్భగవద్గీత అథ సప్తమోధ్యాయః జ్ఞానవిజ్ఞానయోగः శ్రీభగవానువాచ మయ్యాసక్తమనః పార్థ యోగం యుञ्जन्मदाश्रय సంశయం సమగ్రం మామ్యదాజ్ఞాశ్రితశృణు స్వాహా ఇదం వాసుదేవాయ ఇదం నమః జ్ఞానం తేనం సవిజ్ఞానం ఇదం వక్ష్యామి శేషతః యజ్ఞాన్వానేన భూయో జ్ఞాతవ్యమవశిష్యతే స్వాహా ఇదం వాసుదేవాయ ఇదం నమః మనుష్యాణాం సహస్రేషు కశ్చిద్యసిద్ధయే యజామి సిద్ధానాం కశ్చిదామేతి తన్మనా స్వాహా ఇదం వాసుదేవాయ ఇదం నమః భూమిరాపో నరో వాయు బ్రహ్మణో బుద్ధిరేవ చ అహంకార ఇత్యం మే భిన్నానకృతిరష్టరా స్వాహా ఇదం వాసుదేవాయ ఇదం నమః అపరేయామి తస్సజ్ఞానకృతిం నిత్యమేవ జీవభూతాం మహాబాహో యైనం ధార్యతే జగత్ స్వాహా ఇదం వాసుదేవాయ ఇదం నమః ఏతద్యోనీని భూతాని సర్వాణి జీవదాయ అహం కృష్ణస్య జగతః ప్రథమం ప్రళయస్థలా స్వాహా ఇదం వాసుదేవాయ ఇదం నమః మతః పరతరం నాన్యత్ కించిదస్తి ధనంజయ మయి సర్వమిదం ప్రోతం సూత్రే మణిగణా ఇవ స్వాహా ఇదం వాసుదేవాయ ఇదం నమః రసోహమప్సు కౌంతేయ ప్రవాసి సూర్యః ప్రణవః సర్వవేదేషు శతకే పౌరుషం ఋషు స్వాహా ఇదం వాసుదేవాయ ఇదం నమః పుణ్యోగంధవృద్ధీనాం తేజస్య విభావసం జీవనం స్వామి మీరు ఇట్లా నేనే నైట్ స్వాహా వాసుదేవాయ ఇదం నమః సర్వమిదం జగత్
हितं नाभिजानाति स्वाहा इदं वासुदेवाय इदं न मम माये प्रपद्यामि इदं वासुदेवाय इदं न मम नमामि मूढा इदं वासुदेवाय इदं न मम चतुर्विधा भजन्ते मां जनाः सुकृतो यमः आर्तो जिज्ञासुरस्तार्थी ज्ञानी सर्वदा स्वाहा इदं वासुदेवाय इदं न मम तेषां ज्ञानित्यै विशिष्यते यो ज्ञानयोऽहं स्वाहा इदं वासुदेवाय इदं न मम उदारः सर्वैवैति ज्ञानी तत्त्वमेव निमतम् आस्तिकं स्वाहा इदं वासुदेवाय इदं न मम बहुनां जन्मनामन्ते ज्ञानानां प्रपद्यते वासुदेवः सर्वमिदं समात्मं सुदुर्लभः स्वाहा इदं वासुदेवाय इदं न मम कामैस्तैर्ज्ञानानां प्रपद्यन्ते न देवता तं नियममास्ताय प्रकृत्यां स्वाहा इदं वासुदेवाय इदं न मम यो यां तनं भक्तः तस्य तस्याचलं श्रद्धामेव ददामि स्वाहा इदं वासुदेवाय इदं न मम सस्या श्रद्धया युक्ता सस्यानामिहते लभते च ततः कामान् मयैव विहितान् हितान् स्वाहा इदं वासुदेवाय इदं न मम अन्तरस्तु फलं तेषां तत्त्वस्यल्पमेधसां देवान् देवयजोयान्ति मद्भक्ताय मामपि स्वाहा इदं वासुदेवाय इदं न मम अव्यक्तं व्यक्तिमापन्नं मन्यन्ते परं भावमजानन्तो मामप्येमनुत्तमं स्वाहा इदं वासुदेवाय इदं न मम नाहं प्रकाश सर्वस्य भूतमाया समावृतः मूढोऽयं नाभिजानाति लोको मामजमव्ययं स्वाहा इदं वासुदेवाय इदं न मम इदं वासुदेवाय इदं न मम इच्छाद्वेषसमुत्थेन कर्ममोहेन भारत सर्वभूतानि सम्मोहं सर्वे यान्ति परन्तपः स्वाहा इदं वासुदेवाय इदं न मम येषां पापकरं पापं जनानां कर्मणां ते तन्मोहनिर्मुक्ता भजन्ते मां दृढव्रता स्वाहा इदं वासुदेवाय इदं न मम जरामरणमोक्षाय मामाश्रित्य यजन्ते ते ब्रह्मतत्त्वविदुः स्वाहा इदं वासुदेवाय यज्ञं च ये विदो प्रयाणकाले ये विदुर्युक्तचेतसः स्वाहा इदं वासुदेवाय इदं न मम ॐ तत्सदिति श्रीमद्भगवद्गीतासु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः इदं वासुदेवाय इदं न मम सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचा स्वाहा इदं वासुदेवाय इदं न मम श्रीकृष्ण परब्रह्मणे नमः श्रीमद्भगवद्गीता अष्टमोऽध्यायः अक्षरब्रह्मयोगः अर्जुन उवाच किं कर्म पुरुषोत्तम आदिभूतं च किं प्रोक्तम्
आदिदैवं किमुच्यते स्वाहा इदं वासुदेवाय इदं नमः मधुसूदन प्रयाणकाले च कथं ज्ञेयोऽसि यतात्मभिः स्वाहा इदं वासुदेवाय इदं नमः श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्मदृश्यते भूतभावोद्भवकरो विसर्गः कर्म संहितः स्वाहा इदं वासुदेवाय इदं नमः अद्भुतं च नो भावः पुरुषादिदैवतम् अधियज्ञोऽहमेवात्र देहे देहसुतां वर काले च मामेव स्मरन्त्वा कलेवरं यः प्रयाति समद्भावं याति नास्त्यस्य संशयः स्वाहा इदं वासुदेवाय इदं यं यं स्मरद्भावं सदा तद्भावभावितः स्वाहा इदं वासुदेवाय इदं नमः सर्वेषु कालेषु मामनुस्मरयुध्यतः मय्यर्पितमनोबुद्धिं मामे वैश्यस्य संशयः स्वाहा इदं वासुदेवाय इदं नमः अभ्यासयोगयुक्तेन चेतसा ज्ञानगामिना परमं पुरुषं दिव्यं याति पार्थाचितन्यं स्वाहा इदं वासुदेवाय इदं नमः पुराणविश्वासितारम् अनोरणीयां संस्मरेभ्यः सर्वस्य दातारमचित्यरूपम् आदित्यवर्णं तमसा परारां स्वाहा इदं वासुदेवाय इदं नमः प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेश सम्यक् सदं परं पुरुषं वैति दिव्यं स्वाहा इदं वासुदेवाय इदं नमः यदक्षरं वेदविदो वदन्ति विशन्ति यज्जतयो यदिच्छन्तो ब्रह्मचर्यं चरन्ति तदे पदं सङ्ग्रहेण प्रयच्छते स्वाहा इदं वासुदेवाय इदं नमः सर्वद्वाराणि संयम्य मनोहृतिर्युध्य च मौढ्यात्मनः प्राणम् आस्तितो योगधारणं स्वाहा इदं वासुदेवाय इदं नमः ओमित्येकाक्षरं ब्रह्म व्याहरन्मनस्मरान् यः प्रयाति तजं देहं स याति परमां गतिं स्वाहा इदं वासुदेवाय इदं नमः अनन्यचेतसः यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः स्वाहा इदं वासुदेवाय इदं नमः वेद्य पुनर्जन्म दुःखालयं शाश्वतं प्राप्नुवन्ति महात्मानः संसिद्धं परमां गतः स्वाहा इदं वासुदेवाय इदं नमः पुनर्जन्म न विद्यते स्वाहा इदं वासुदेवाय इदं नमः सहस्रयुगपर्यन्तम् आर्यं ब्रह्मणो विदुः रात्रिं युगसहस्रान्तं देवोरात्रविदो जनाः स्वाहा इदं वासुदेवाय इदं नमः अव्यक्ताव्यक्तयः सर्वा प्रभवन्त्यहरागमे रात्र्यागमे प्रलीयन्ते तत्रैव व्यक्तसंज्ञके स्वाहा इदं वासुदेवाय इदं नमः भूतग्रामसेवायं भूत्वा भूत्वा प्रलीयते रात्र्यागमे वशः पार्थ प्रभवत्यहरागमे स्वाहा इदं वासुदेवाय इदं नमः परस्मातु भावोऽन्यो व्यक्तो व्यक्तः सनातनः यः सर्वेषु भूतेषु नश्यति न विनश्यति स्वाहा इदं वासुदेवाय इदं नमः व्यक्तोऽक्षरैर्युक्तः तमावर्णनाम्यतिं यः प्राप्य न निवर्तन्ते तद्धाम परमं मम स्वाहा इदं वासुदेवाय इदं नमः पुरुषस्य परः पार्थ भक्त्या लभ्या समन्यया यस्यान्तानि भूतानि
तेन सर्वमिदं ततं स्वाहा इदं वासुदेवाय इदं नमः पुरुषसारमं पार्थ आहुतिं चैव योगिनः प्रयातायाति तं कालं वक्ष्यामि भरतर्षभ वासुदेवाय नमः अग्निज्योतिः शुक्ला षण्मासा उत्तरायणं तत्र प्रयाता गच्छन्ति ब्रह्म ब्रह्म विरोजना स्वाहा इदं वासुदेवाय इदं नमः धूमो रात्रिस्तदा कृष्ण षण्मासा दक्षिणायनं तत्र चन्द्रमसां ज्योतिः योगी प्राप्य विवर्तते स्वाहा इदं वासुदेवाय इदं नमः शुक्लकृष्णे गतिः च जगतः शाश्वते मते एवया यातनावृत्तिं मन्यया वर्तते पुनः स्वाहा इदं वासुदेवाय इदं नमः नैते स्मृतिपार्थ जनां योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन स्वाहा इदं वासुदेवाय इदं नमः येषु यज्ञेषु तपस्सु चैव दानेषु यः पुण्यफलं प्रतिष्ठम् अध्येति तत्सर्वमिदं विदित्वा योगी परस्तामुपैति च स्वाहा इदं वासुदेवाय इदं नमः तొమ్మిది కూడా చెప్పిరా इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अक्षर परब्रह्म योगो नाम अष्टमोऽध्यायः वासुदेवाय नमः सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यो स्वाहा इदं वासुदेवाय इदं नमः ॐ श्रीकृष्ण परब्रह्मणे नमः श्रीमद्भगवद्गीता अथ नवमोऽध्यायः राजविद्या राजविद्योगः श्रीभगवानुवाच इदं तु ते विद्यतमं प्रवक्ष्याम्यस्तुभ्यं ज्ञानविज्ञानसहितं यज्ञात्वा मोक्षसे शुभात् स्वाहा इदं वासुदेवाय इदं नमः राजविद्या राजगुह्यं पवित्रं इदमुत्तमं प्रत्यक्षावगमं धर्म्यं सुसुखं धर्ममव्ययं स्वाहा इदं वासुदेवाय इदं नमः अश्रद्धवान् पुरुष धर्मस्यास्य परन्तप अप्राप्यमां विवर्तन्ते मृत्युसंसारं स्वाहा इदं वासुदेवाय इदं नमः ततलिदं सर्वं जगदव्यक्तमूर्तिना मत्सानि सर्वभूतानि न चाहं तेष्वस्थितः स्वाहा इदं वासुदेवाय इदं नमः मया भूतानि पश्यते लोकमेश्वरं भूतभूत च भूतस्थो ममात्मा भूतभावनः स्वाहा इदं वासुदेवाय इदं नमः तदाकाशस्थितो नित्यं वायुः सर्वत्र व्योमः तदा सर्वाणि भूतानि मत्सानित्युपधारय देवाय नमः सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकं कल्पक्षये पुनस्तानि कल्पादेषु सृजाम्यहं स्वाहा इदं वासुदेवाय इदं नमः प्रकृतिं साम्यमस्तव्य विसृजामि पुनः पुनः भूतग्राममिमं कृष्णं प्रकृते బిస్లెత్తలేదు ఇక మీకు इदं वासुदेवाय इदं नमः न च मां कर्माणि विवर्धन्ति మీరు ఇట్లా उदासीनमदासीनं ఫ్రీగా ఉంటుంది ఇట్లా स्वाहा इदं वासुदेवाय इदं नमः मया यक्षेण प्रकृतिं सुयते सचराचरं हेतुनानेन कौन्तेय जगद्दि परिवर्तते स्वाहा इदं वासुदेवाय इदं नमः अवजानन्ति मां मूढा मानुषं तन्माश्रितं परं भावमजानन्तो मम भूतमहेश्वरं स्वाहा इदं वासुदेवाय इदं नमः मोहाशामोहकर्माणो मोहज्ञानाञ्चेतसः राक्षसीमासुरीं चैव प्रकृतिमोहिनीं स्थिताः स्वाहा इदं वासुदेवाय इदं नमः महात्मानस्तु मां प्राप्त
दैवी प्रकृतिमाश्रिता भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययं स्वाहा इदं वासुदेवाय नमः सततं कीर्तयन्तो मां यदन्तच्छत्रव्रता नमस्यन् सच्च मां भक्त्या नित्ययुक्ता उपासते स्वाहा इदं वासुदेवाय नमः ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखं स्वाहा इदं वासुदेवाय नमः अहं क्रतुरहं यज्ञं स्वदाहमहमौषधम् मन्त्रोऽहमहमेवाज्यम् अहमग्निरहं कृतं स्वाहा इदं वासुदेवाय नमः पिताहमस्य जगतो माता दाता पितामहः वेद्यं पवित्रमोङ्कार रुक्सामयविरेवता स्वाहा इदं वासुदेवाय नमः गतिर्भक्ता प्रभुसाक्षी निवासं शरणं सुहृत् प्रणवप्रलयस्थानं निधानं बीजमव्ययं स्वाहा इदं वासुदेवाय नमः तवाम्यहमहं वर्षं निर्गृह्णामुच्ययामि च अमृतं चैव मृत्यु च सदसच्चाहमर्जुन स्वाहा इदं वासुदेवाय नमः सोमवाभूतपापा यज्ञैर्विघ्नः सद्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यां दिव्येव भोगान् स्वाहा इदं वासुदेवाय नमः एतं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मध्यलोकं विशन्ति एवं त्रये धर्ममनुप्रपन्ना तथागतं कामकामालभन्ते स्वाहा इदं वासुदेवाय नमः अनन्या चिन्तयन्तो मां ये जनाः परिभासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहं स्वाहा इदं वासुदेवाय नमः ये शल्यदेवता भक्त्या यजन्ते श्रद्धयान्विता तेऽपि मामेव कौन्तेय यजन्ते विधिपूर्वकं स्वाहा इदं वासुदेवाय नमः अहं हि सर्वज्ञानं भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तद्वेनात्यज्यवन्ति ते स्वाहा इदं वासुदेवाय नमः यान्ति देवलता देवान् पितॄन् यान्ति पितृव्रता भूतानि यान्ति भूतेभ्य यान्ति मध्याजिनोऽपि मां स्वाहा इदं वासुदेवाय बलद्वयं भक्त्या प्रयच्छति तदहं भक्तुप्रवृतम् अश्नामि प्रयतात्मनः स्वाहा इदं वासुदेवाय नमः यत्करोषि यदश्नासि यज्जुहोषि तदासि यत् यत्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणं स्वाहा इदं वासुदेवाय नमः शुभाशुभफलैरेव मोक्षसे कर्मबन्धनैः सन्न्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यसि स्वाहा इदं वासुदेवाय नमः समोऽहं सर्वभूतेषु न मे दुष्टोऽस्ति न प्रियः ये भजन्ति मां भक्त्या मयि ते येषु चाप्यहम् इदं वासुदेवाय नमः चेत् सुदुरासारः भजते मामनन्यभाक् साधुरेव समन्तव्यः सम्यक् दोषसः इदं वासुदेवाय नमः चित्तं भवति धर्मात्मा सच्चान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति इदं वासुदेवाय नमः मां हि पार्थव्यपाश्रित्य येषु पापयोनयः श्रियो वैशा तथा शूद्र येषु यान्ति परां गतिं स्वाहा इदं वासुदेवाय नमः किं पुनर्ब्रह्मणा पुण्या संस्काराजस्य यस्तदा अनित्यमसुखं लोकं न प्राप्य भजस्व मां स्वाहा इदं वासुदेवाय नमः मन्मना भव मद्भक्तो मद्यादि मां नमस्कुरु मामे वैश्यसि नित्यैवम् आत्मानं मत्परायणः
तदस्तु मामे वैश्यसुतस्तु आत्मानं मत्परायणः इदं वासुदेवाय नमः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजविद्यायोगो नाम नवमोऽध्यायः। పదో అధ్యాయం మొత్తం చదువు. సర్వధర్మాన్ కాలేదు. పదో అధ్యాయం మొత్తం శరణం ప్రజా అహం త్వా సర్వపాపేభ్యో మోక్షయిష్యామి మా శుచా స్వాహా. తొమ్మిదో అధ్యాయం అయిందమ్మా. పదవ చదువుదాం. 10:30 అవుతుంది. 10 చదువుండ్రి అంటున్నావా? ఏ మళ్ళీ రేపు చదువుతాను 11, 12 20 అయితే 3 అయిపోతుంది. 4 చదువుతాం కావాలి. అమ్మగారి మనసులో అయ్యేది కదా. చదవాలి. పదో అధ్యాయం అంటే 35 దాకా. ఇది దశమాధ్యాయం ఒకటి చదవాలి. శ్రీమద్భగవద్గీత అసదశమోధ్యాయః విభూతియోగః శ్రీభగవానువాచ భూయేవ మహాబాహో శృణుమే పరమం వచః యత్తేహం ప్రీయమాణాయ వక్ష్యామి తదాజ్ఞయా. వాసుదేవాయ నమః. చదువుతామ్మా. అమ్మగారు ఆర్డర్ ఇచ్చింది కదా. నా పేరెంట్లో ఇదం వాసుదేవాయ నమః. లోకమహేశ్వరం అసమూఢసమర్థేషు సర్వపాపైర్ముచ్యతే. ఇదం వాసుదేవాయ నమః. రుద్రాణాం సమ్మోహః సత్యం బ్రహ్మశమః సుఖదుఃఖం భవో భయం చ భయమేవ చ. స్వాహా. ఇదం వాసుదేవాయ నమః. అహింసా సమతా తుష్టి తపోదానం విరోయశః భవతి భాగవతానాం మత్తమేవ బుద్ధిర్విదా. స్వాహా. ఇదం వాసుదేవాయ నమః. మహర్షయ సప్త పూర్వే చత్వారో మనవస్తదా మద్భావామానసా జాతా తేషాం లోక ఇమా ప్రజా. స్వాహా. ఇదం వాసుదేవాయ నమః. ఏతాం విభూతియోగం చ మమ యోగేతి తత్వతా సోమికంపేన యోగేన యుజ్యతే నాత్ర సంశయः. స్వాహా. ఇదం వాసుదేవాయ నమః. అహం సర్వస్య ప్రభవో మత్తః సర్వం ప్రవర్తతే ఇది మత్వా భజంతే మాం బుధా భావ సమన్వితః. స్వాహా. ఇదం వాసుదేవాయ నమః. నచిత్తా మద్గత ప్రాణ బోధయంత పరస్పరం కథయంత చ మాం నిత్యం దుష్యంతి చ రమణం. స్వాహా. ఇదం వాసుదేవాయ నమః. తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి విబుద్ధియోగం ఏన మాముపయాంతి తే. స్వాహా. ఇదం వాసుదేవాయ నమః. జ్ఞానజం తమః నాశయామ్యాత్మభావస్థో జ్ఞానదీపేన భాస్వతా. స్వాహా. ఇదం వాసుదేవాయ నమః. అర్జున ఉవాచ పరం బ్రహ్మ పరం ధామ పవిత్రం పరమం భవాన్ పురుషం శాశ్వతం దివ్యం ఆదిదేవ. దేవమజం విభుం. స్వాహా. ఇదం వాసుదేవాయ నమః. ఆసుమోచయ సర్వే దేవర్షిర్నారదస్తదా అసితో దేవలో వ్యాస స్వయం శైవ రవీషు మే. స్వాహా. ఇదం వాసుదేవాయ నమః. సర్వమేకృతం మన్యే యన్మాం వదసి కేశవః నైతే భగవాన్ వ్యక్తిం విదుర్దేవానదానః. స్వాహా. ఇదం వాసుదేవాయ నమః. స్వయమేవాత్మనాత్మానం వేదత్వం పురుషోత్తమః భూతభావన భూతేశ దేవదేవ జగత్పతే. స్వాహా. ఇదం వాసుదేవాయ నమః. వక్తుమర్హస్య శేషేణ దివ్యాత్మవిభూతయః యాభిర్విభూతిర్లోకానాం ఇమం త్వం వ్యాప్యతిష్టతి. స్వాహా. ఇదం వాసుదేవాయ నమః. సదా పరిచింతయ ఏషు కేషు చ భావేషు చింత్యోస్వ భగవన్మయా. స్వాహా. ఇదం వాసుదేవాయ నమః.
विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूयः कथय तृप्तिरिः ततो नास्ति मे मृतम् इदं वासुदेवाय इदं श्रीभगवानुवाच अन्तते कथयिष्यामि दिव्याख्यात्मानि भूयः कालान्यतः कुरुश्रेष्ठ नास्मत्यो विस्तरस्य मे इदं वासुदेवाय इदं नमः अहमात्मा गुडाकेश सर्वभूताशय स्थितः अहमादित्यमध्यच्छ भूतानामन्त एव च इदं वासुदेवाय इदं नमः आदित्यानामहं विष्णु ज्योतिषां रविरंशुमान् परिचिर्मरुतामस्मि नक्षत्राणामहं शशी इदं वासुदेवाय इदं नमः वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतसा इदं वासुदेवाय इदं नमः रुद्राणां शङ्करश्चास्मि वित्तेषो यक्षरक्षसां पशूनां पावकश्चास्मि इदं वासुदेवाय इदं नमः इदं वासुदेवाय इदं नमः महर्षीणां भृगुरहं विरामस्वैकमक्षरं यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः इदं वासुदेवाय इदं नमः अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलोऽस्मि इदं वासुदेवाय इदं नमः उच्चैश्रवसमस्वानां विद्धिमाममृतोद्भवम् ऐरावतं प्रजयित्राणां नराणां च नराधिपम् इदं वासुदेवाय इदं नमः आयुधानामहं वज्रं वेणूनामस्मि कामधुक् प्रजनच्चास्मि गन्धर्पः सर्पाणामस्मि वासुकी इदं वासुदेवाय इदं नमः अनन्ताक्षास्मि नागानां वर्णो यादसादहं पितॄणामर्यमा चास्मि यमयः संयमतामहम् इदं वासुदेवाय इदं नमः चास्मि दैत्यानां कालः कलयदामहं मृगाणां च मृगेन्द्रोऽहं वैनतेयश्च पक्षिणां इदं वासुदेवाय इदं नमः पवनं पवतामस्मि रामशस्त्रमृतामहं जशानां मकरश्चास्मि स्रोतसामस्मि चान्नवी इदं वासुदेवाय इदं नमः सर्गाणामादिरन्तश्च मध्यं चैवाहमर्जुन आध्यात्मविद्यानां राजां प्रवदतामहं इदं वासुदेवाय इदं नमः अक्षराणामकारोऽस्मि वंशं सामासिकस्य च अहमेवाक्षरकालो राताहं विश्वतोमुखः इदं वासुदेवाय इदं नमः मृत्युसर्वहरस्साहं उद्भवश्च भविष्यतां कीर्तिश्रीर्वाचनारेण स्मृतिर्मेधा इदं वासुदेवाय इदं नमः गृहस्थापसदासाम्नां गायत्री छन्दसामहं मासानां मार्गशीर्षोऽहं ऋतूनां समादरः इदं वासुदेवाय इदं नमः यूतं जयरामस्मि तेजस्तेजस्विनामहं जयोऽस्मि व्यवसायोऽस्मि सत्यं सर्वकामहं इदं वासुदेवाय इदं नमः ऋषीणां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनां व्यासः कवीनां जनार्दनः इदं वासुदेवाय इदं नमः दण्डोदकमस्मि वीर्यस्मि दिगीषतां मौनं चैवास्मि विद्यानां ज्ञानवतामहं इदं वासुदेवाय इदं नमः यच्चापि सर्वभूतानां बीजं ततः अर्जुन न सदस्ति विना यस्यात् शाहुमुखाक्षराक्षरम् इदं वासुदेवाय इदं नमः नान्तोऽस्मि मम दिव्यानां विभूतेनां परन्तप देशमुद्देशतः प्रोक्तो
సంభవం స్వాహా ఇదం వాసుదేవాయ ఇదం నమః అథవా బహునైవేన యజ్ఞానేన నరార్జున నిష్క్రమ్యాహమిదం కృష్ణం ఏకాంశేన స్థితో జగత్ స్వాహా ఇదం వాసుదేవాయ ఇదం నమః తత్సత్నైతేన యజ్ఞానేన నరార్జున నిష్క్రమ్యాహమిదం కృష్ణం ఏకాంశేన స్థితో జగత్ ఇదం వాసుదేవాయ ఇదం నమః ఓం తత్సది శ్రీమద్భగవద్గీతాసు ఉపనిషత్తు బ్రహ్మ విద్యాయాం యోగశాస్త్రే శ్రీకృష్ణార్జున సంవాదే విభూతి యోగో నామ దశమోధ్యాయః. ఇదం వాసుదేవాయ ఇదం నమః సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వా సర్వపాపేభ్యో మోక్షయిష్యామి మా శుచాః. స్వాహా ఇదం వాసుదేవాయ ఇదం నమః ఏకాదశి శ్రీకృష్ణ పరబ్రహ్మణే నమః. శ్రీమద్భగవద్గీత అథ ఏకాదశోऽధ్యాయः. విశ్వరూపసప్తర్షణయోగः. అర్జునోవాచ మదనుగ్రహాయ పరమం పుణ్యమధ్యాత్మసంచితం యత్త్వయోక్తం వచస్సేన మోహోऽయం విగతో మమ. స్వాహా ఇదం వాసుదేవాయ ఇదం నమః మహత్యం. మీ నారాయణ గీతాశ్రయోహం తిష్టామి గీతామే చోష్టం గీతాజ్ఞానముపాశ్రిత్య త్రిలోకాన్ పాలయామ్యహం. స్వాహా ఇదం వాసుదేవాయ ఇదం నమః అంతమాత్రాక్షరాన్నిత్యం సన్నిధురాజ్య పదాత్మికః చిదానందేన గీతామే పరమవిద్య గంధంగా గీతామే పరమవిద్య కర్మనిర్వాణ అంతమాత్రాక్షరాన్నిత్య సన్నిధురాజ్య పదాత్మికః. ఇదం వాసుదేవాయ ఇదం నమః ఉదాహరణేన కృష్ణేన రోగా సంపుతోర్జనం వేదత్రయీకరానంద తత్వార్థజ్ఞానమంజస. ఇదం వాసుదేవాయ ఇదం నమః వేదత్రయీస్మరణ. అయిపోయించాలి మూడు కదా మూడు కలిపి 10 వరకు చదువుతారేమంటే చదువుతుంది ఆయన తప్ప చదువుతుంది యోష్టాదశజపేనిత్యం నరోంగి విరలాసః జ్ఞానసిద్ధిం సలభతే తతో యాతి పరం పదం. ఇదం వాసుదేవాయ ఇదం నమః ఇదే మంచిగా యాదుకుంటుంది. రేపు భగవంతుడు దయాలు అంటే మేము అర్థం లోకం విద్మహి పూర్ణ వైష్ణవి విష్ణుశ్రీ వైష్ణవశ్రీ వైష్ణవశ్రీ వాళ్ళది బర్త్డే ఉంది అలా జన్మదిన శుభాకాంక్షలు చెప్పుకుంటూ ఆ ప్రేమకులు వాళ్ళకు ఆయురారోగ్యాలు ఇవ్వాలని కోరుకుంటూ మహామృత్యుంజయ మంత్రం మనం కొనసాగుతాం. ఓం త్రయంబకం యజామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకమివ బంధనాం మృత్యోర్వృక్షీయమామృతాః. స్వాహా ఇదం మహామృత్యుంజయాయ ఇదం నమః. ఓం త్రయంబకం యజామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకమివ బంధనాం మృత్యోర్వృక్షీయమామృతాః. స్వాహా ఇదం మహామృత్యుంజయాయ ఇదం నమః. ఓం త్రయంబకం యజామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకమివ బంధనాం మృత్యోర్వృక్షీయమామృతాః. స్వాహా ఇదం మహామృత్యుంజయాయ ఇదం నమః. ఓం త్రయంబకం యజామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకమివ బంధనాం మృత్యోర్వృక్షీయమామృతాః. స్వాహా ఇదం మహామృత్యుంజయాయ ఇదం నమః. ఓం త్రయంబకం యజామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకమివ బంధనాం మృత్యోర్వృక్షీయమామృతాః. స్వాహా ఇదం మహామృత్యుంజయాయ ఇదం నమః. ఓం త్రయంబకం యజామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకమివ బంధనాం మృత్యోర్వృక్షీయమామృతాః. స్వాహా ఇదం మహామృత్యుంజయాయ ఇదం నమః. ఓం త్రయంబకం యజామహే సుగంధిం పుష్టివర్ధనం
उर्वारुकमिव वन्दनात् मृत्योर्मृच्छीयमामृता स्वाहा इदं महामृत्युञ्जयाय नमः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनात् मृत्योर्मृच्छीयमामृता स्वाहा इदं महामृत्युञ्जयाय नमः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनात् मृत्योर्मृच्छीयमामृता स्वाहा इदं महामृत्युञ्जयाय